ಹರಿ ಓಂ ನಮಸ್ಕಾರ ವೀಕ್ಷಕರೇ ಇವತ್ತೊಂದು ದಿವಸ ನಾವು ಬಾಗ್ಲೂರಿನ ಅಮ್ಮನ ದೇವಸ್ಥಾನದಲ್ಲಿದ್ದೇವೆ ಸಾಗಲೇಟಿ ಬಾಗ್ಲೂರು ಇದು ಯಾತಕ್ಕೆ ಇದನ್ನು ಬಿಡಬೇಕಂದ್ರೆ ಎರಡು ಮೂರು ಬಾಗ್ಲೂರಿದೆ ನಮ್ಮ ವೀಕ್ಷಕರಿಗೆ ನಮ್ಮ ಈ ಪ್ರಸಿದ್ಧವಾದ ದೇವಸ್ಥಾನ ಇವತ್ತು ಶುಕ್ರವಾರದ ವಿಶೇಷವಾದ ಪೂಜೆಯನ್ನು ನೋಡೋಣ ತಮ್ಮೆಲ್ಲರಿಗೂ ಆತ್ಮೀಯ ಸ್ವಾಗತ ಹರಿ ಓಂ ನಮಸ್ಕಾರ ನಮಃ हरिः ओ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावहा ताम् महावह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमद्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपः पये श्रीर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् दामि भोपह्वये श्रियम् चन्द्राम् प्रभासा यशसा लोके श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तुमायान्तरायाश्च बाह्या अलक्ष्मीः उभैतुमाम् देवसकः कीर्तिश्च मणिना सह दुर्भोतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे शक्तिवासामनाम् घ्येष्ठामलक्ष्मीम् नाशयाम्यहम् अभो दिवस वृद्धिम् च सर्पान्यर्नगमे गृहात् ब्रन्धद्वाराम् दुराकर्शाम् नित्यपुष्टाञ्च दीशीम् ईश्वरेणम् सर्वभूतानाम् ोपह्वये श्रियम् पदस काममा गोतिम् वाचः सत्यभीमी पशूनाम् रोगवन्दस्य मयि श्रीश्रयताम् यशः कर्दमे नः प्रजाभूता मयि सम्भव श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आभस्वजन्तस्निग्नातिचिक्ली तपस मे गृहे निच देवीम् वातरं श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् धेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातपेदो महावहा आर्द्रा यः करिणीम् यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावहा ताम् महावह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् प्रभूतङ्गावो दास्योऽश्वान् विन्देयम् पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरिः ಇಷ್ಟೊತ್ತವರೆಗೆ ನಮ್ಮ ದರ್ಶನ ವಾಹಿನಿಯ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೋಡಿದ ತಮ್ಮೆಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು ಹಾಗೂ ಈ ನಮ್ಮ ಚಾನಲ್ನವರಿಗೆ ಕಾರ್ಯಕ್ರಮಗಳು ತಮಗೆ ಇಷ್ಟವಾದಲ್ಲಿ ತಾವು ಲೈಕನ್ನು ಮಾಡಿ ಈಗಲೇ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಮತ್ತೊಂದು ವಿಶೇಷ ಆತ್ಮೀಯತೆ ನಿಮ್ಮ ಸಮೀಪದಲ್ಲಿ ವಿಷ್ಣುವಿನ ದೇವಸ್ಥಾನ ಯಾವುದಿದ್ದರೂ ನಮ್ಮ ಕಾಮೆಂಟ್ಸ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ತಿಳಿಸಬೇಕಾಗಿ ವಿನಂತಿ ನಮಸ್ಕಾರ How do you hold them?